नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं चम्पूकाव्यस्य अष्टमभागस्य विषये आलोचयामः। एतस्य चम्पूकाव्यस्य अष्टमभागस्य विषयस्य नाम भवति उदयसुन्दरी कथा चम्पूकाव्यं स्वढ्ढलाः। तर्हि आगच्छन्तु विषयारम्भं कुर्मः। उदयसुन्दरी चम्पूकाव्यम् एकं चम्पूकाव्यं भवति। उदयसुन्दरी चम्पूकाव्यं स्वढ्ढलाः रचितवान्। उदयसुन्दरी चम्पूकाव्यं कस्मात् कारणात् चम्पूकाव्यं भवति इत्युक्ते तस्मिन्नेव चम्पूकाव्ये गद्यपद्य समप्राधान्यत्वेन वर्णना कृता अस्ति इत्यस्मादेव कारणात्। उदयसुन्दरी चम्पूकाव्यं यद्भवति तस्मिन् चम्पूकाव्ये अष्टौ उच्छ्वासाः सन्ति। उदयसुन्दरी चम्पूकाव्ये उदयसुन्दरी मलयवाहनयोः प्रेमकथा वर्णिता अस्ति। उदयसुन्दर्याः पितुः नाम नागराजः आसीत्। मलयवाहनस्य पितुः नाम प्रतिष्ठाननरेशः अभवत्। यथा बाणभट्टः हर्षचरिते अनेकान् कविवरान् एव अस्मरत्, तथैव उदयसुन्दरी चम्पूकाव्येऽपि स्वढ्ढलाः अनेकान् कविवरान् अस्मरत्। स्वढ्ढलाः उदयसुन्दरी चम्पूकाव्ये एतान् एव कविवरान् अस्मरत्। ते च कविवराः इत्थं भवन्ति यथा वाल्मीकि, व्यासः, वाक्पतिराजः, मायुराजः, विशाखादत्तः, गुणाढ्यः, भर्तृमेण्ठः, कालिदासः, बाणभट्टः, भवभूतिः, अभिनन्दः, यायावरः अथवा राजशेखरः, कुमारदासः, भासः इत्येतान् चतुर्दश कविवरान् उदयसुन्दरी चम्पूकाव्ये स्वढ्ढलाः एव अस्मरत्। स्वढ्ढलाः उदयसुन्दरी चम्पूकाव्ये यादृशीं कथाम् अकथयत्। तासु एव कथासु इमे एव राजानः स्मृताः सन्ति स्वढ्ढलेन। ते च राजानः इत्थं भवन्ति यथा चित्तराजनागार्जुनः, मुन्मुनिराजः, कोङ्कणनरेशः, वत्सराजः, लाटमहीपः इत्यादीन् पंच राज्ञः सह
उदय सुंदरी चंपू काव्ये वर्णयत् सोढ्ढलस्य आश्रयदाता यह राजा आसीत् तस्य राज्ञः नाम भवति लाटमहीपः लाटमहीपतिः चालुक्यवंशे जनीं लब्धवान् सोढ्ढलः स्वस्य आश्रयदातुः लाटमहीपति विषये उदय सुंदरी कथा ग्रंथे एवं अलिखत यथा बाणस्य हर्षचरिते निशितामुदीख्य शक्तिः नकोत्र कविता स्वमदं त्यजन्ति अत्र निशितापदेन लाटमहीपतेः ग्रहणं भवति। सोढ्ढलः बाणभट्टं कविवरम् एव अनुसरणम् अकरोत्। सोढ्ढलस्य उदयसुन्दरी कथा चंपूकाव्यस्य शैली मौलिकी सरसा च आसीत्। सोढ्ढलः एतान् एव ग्राम्य शब्दान् अस्मरत् ते च ग्राम्य शब्दाः इत्थं भवन्ति यथा क्षक झंप इति। उदय सुंदरी कथा चंपूकाव्यस्य प्रथमाध्याये कवेः आत्मकथा दत्ता अस्ति अथवा प्रथमोच्छ्वासे अथवा प्रथमाश्वासे कथा दत्ता अस्ति। उदय सुंदरी कथा चंपूकाव्ये नायकः मलयवाहनः भवति। उदय सुंदरी कथा चंपूकाव्ये नायिका उदय सुंदरी अस्ति। उदय सुंदरी कथा चंपूकाव्ये अंगीरसः शृंगारः भवति। उदय सुंदरी कथा चंपूकाव्ये वृत्तिः कैशिकीः अस्ति। उदय सुंदरी कथा चंपूकाव्ये गौड़ी रीति भवति। उदय सुंदरी कथा चंपूकाव्ये सोढ्ढलस्य प्रधानालंकारः श्लेषालंकारः भवति। उदय सुंदरी कथा चंपूकाव्ये प्रधान गुणः ओजो गुणः अस्ति। अद्य एतावत् पर्यन्तम् अष्टमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः नवमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।